अपना शौचालय खुद साफ करने में कोई शर्म नहीं होनी चाहिए। मैं चाहता हूं कि देश प्रधानमंत्री नरेंद्र मोदी गांधीनगरे वाइब्रेंट गुजरात ग्लोबल समिट इत्येतत् उद्घाटयेत्। ग्लोबल फिनटेक लीडरशिप फोरम इत्यस्य शीर्षोद्योगपतिनः सम्मिलेत् प्रधानमंत्री। महाराष्ट्रे शिवसेना विधायकानाम् अयोग्यता प्रकरणे विधानसभाध्यक्षस्य निर्णयः अद्य। निर्णयेन मुख्यमन्त्रिणः एकनाथ शिन्देः इत्यस्य अथ तदीयसमूहस्य 16 विधायकानां भाग्यनिर्धारणम्। उत्तरभारते शीतलहर्याः प्रकोपः प्रवर्तमानः। ऋतुविभागेन आगामि दिनत्रयं यावत् अत्यन्तनीहारस्थितेः अनुमानं संसूचितम्। हिमाचलप्रदेशस्य खुफरीं समेत्य ऊर्ध्ववर्तिभागेषु ऋतोः प्रथमः हिमपातः। मुम्बै महानगरे अभवत् वृष्टिः। संयुक्तराज्य अमेरिकायाः पूर्वराष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य निर्वाचनपरिणामपरिवर्तनविधेयके विषयके प्रवर्तमाने वादप्रकरणे सुरक्षाविषये न्यायाधीशैः प्रकटितः सन्देहः। ट्रम्प इत्यसौ पुनः राष्ट्रपतिरूपेण निर्वाचिते सति बाइडेन आलक्ष्य वादं पञ्जीकर्तुम् उक्तवान्। मलेशिया ओपन बैडमिंटन प्रतियोगितायां लक्ष्यसेनः, एच.एस. प्रणॉयः अथ चिराग शेट्टी, सात्विकसाईराज, रंकीरेड्डी इत्येतेषां युगलानि करिष्यन्ति। समाह्वानप्रदर्शनं श्रीकान्त तनीषा अश्विनी इत्यनयोः युगलं प्राप्तवत् द्वितीयचक्रम्। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेंद्र मोदी अद्य गांधीनगरस्य महात्ममन्दिरे ऐषमः वाइब्रेंट गुजरात ग्लोबल समिट इत्येतस्य शिखरसम्मेलनस्य उद्घाटनं कुर्यात्। शिखरसम्मेलनस्य विषयः अस्ति गिफ्ट इट टू द फ्यूचर, अर्थात् भविष्यस्य द्वारम् इति। अत्र शिखरसम्मेलने 34 सहभागिदेशाः अथ 16 सहभागिसङ्घटनानि सहभागितां समाचरन्ति। एतदतिरिच्य उत्तरपूर्वीयक्षेत्रविकासमन्त्रालयः उत्तरपूर्वीयक्षेत्रेषु निवेशावसरान् प्रदर्शयितुं वाइब्रेंट गुजरात इति मञ्चस्य उपयोगं करिष्यति। शिखरसम्मेलने प्रौद्योगिकी, नवाचार, सतत विनिर्माण, नवीकरणीयोर्जा, स्थिरता सन्निभेषु विश्वस्तरीयप्रासङ्गिकविषयेषु संगोष्ठी सम्मेलनानि समेत्य विभिन्नेषु कार्यक्रमेषु अध्यक्षतां करिष्यति प्रधानमन्त्री। शिखरसम्मेलनस्य उद्घाटनानन्तरं प्रधानमन्त्री मोदी शीर्षाणां वैश्विकसमवायानां मुख्यकार्यकार्यधिकारिभिः समं मन्त्रणां समाचरिष्यति। अनन्तरं सः अद्यैव गिफ्ट सिटी इत्यत्र अपि गच्छेत्। तत्र सायं ग्लोबल फिनटेक लीडरशिप फोरम इत्यत्र मञ्चे व्यापारजगतः प्रमुखैः जनैः समं चर्चाम् अपि कुर्यात्। इतः पूर्वं गतदिने प्रधानमन्त्री नरेंद्र मोदी ऐषमः वाइब्रेंट गुजरात ग्लोबल ट्रेड शो इत्येतस्य उद्घाटनं कृतवान्। तेन सह मोजाम्बिक तिमोर लेस्ते इति देशस्य राष्ट्रपतिः अपि उपस्थितः आसीत्। अत्रान्तरे प्रधानमन्त्री एकं स्मारकं, प्रैषपत्रं, चिटिकाम् अथ पणकम् अपि प्रकाशितवान्। तदनन्तरम् असौ प्रदर्शनीम् अपि अवलोकितवान्। अत्र प्रदर्शिन्याम् अत्याधुनिकप्रविधिपरकाणाम् अनेकेषाम् उत्पादानां प्रदर्शनं कृतमस्ति। महाराष्ट्रस्य राजनीतिदृष्ट्या अद्य अतीव महत्त्वपूर्णं दिनमस्ति। तत्र विधानसभायाः अध्यक्षः राहुल नार्वेकरः शिवसेनायाः विधायकानाम् अयोग्यताप्रकरणे अद्य स्वीयं निर्णयं श्रावयितुं शक्नोति। निर्णयप्रकाशनात् प्राक् अध्यक्षः राहुल नार्वेकरः एकं वक्तव्यं प्रकाशितवान्, यत्र तेन कथितं यत् याचिकासु निर्णयः विधिसम्मतः स्यात्। अवधेयं यत् एतत् प्रकरणं शीर्षन्यायालये अपि उपस्थापितं, परं न्यायालयेन एतस्मिन् प्रकरणे विधानसभाध्यक्षाय निर्णयार्थम् अधिकारः प्रदत्तः।
एतन्मध्ये उक्तप्रकरणे निर्णयात् प्राक् विधानसभाध्यक्षस्य महाराष्ट्रमुख्यमन्त्रिणा समं समाचरितम् उपवेशनम् उद्धव ठाकरे इत्येतस्य शिवसेनादलेन अनुचितं प्रतिपादितम् अथ शीर्षन्यायालये गतम्। अत्रान्तरे विधानसभायाः अध्यक्षः उक्तवान् यत् सः निर्वाचनक्षेत्रसम्बद्धेषु प्रकरणेषु विचारार्थं मुख्यमन्त्रिणं मिलितवान्। उद्धव ठाकरे इत्यनेन इत्थं वृथा नैव सम्भाषणीयम्। पूर्वराष्ट्रपतिः रामनाथ कोविन्दः अद्य दिल्लीस्थितस्य भारतीयजनसञ्चारसंस्थानस्य IIMC इत्येतस्य पञ्चमे दीक्षान्तसमारोहे सम्मिलितः स्यात्। अत्र दीक्षान्तसमारोहे विगते वर्षद्वये संस्थानस्य समेषां 6 केन्द्राणाम् उत्तीर्णेभ्यः विद्यार्थिभ्यः स्नातकोत्तर डिप्लोमा इति प्रमाणपत्राणि प्रदास्यन्ते। अत्रान्तरे उत्कृष्टप्रदर्शनं कृतवद्भ्यः आहत्य 65 विद्यार्थिभ्यः अपि पदकानि प्रदास्यन्ते। ध्येयं यत् IIMC इति संस्थानं जनसञ्चारक्षेत्रे शिक्षाप्रदातृषु संस्थानेषु देशस्य प्रमुखं संस्थानम् अस्ति इति। रक्षामन्त्री राजनाथसिंहः लण्डननगरं गतः अस्ति। तत्र सः BAPS इति स्वामिनारायणमन्दिरम् उपेत्य पूजाम् अनुष्ठितवान्। इतः पूर्वं रक्षामन्त्री तत्र स्थितम् अम्बेडकर सङ्ग्रहालयं गतवान्। वार्ताहरैः समं वार्ताप्रसङ्गे रक्षामन्त्री उक्तवान् यत् भारत ब्रिटेन् इति देशद्वयं द्वयोः देशयोः मध्ये सुदृढरणनीतिकसम्बन्धान् कामयति। अत्रान्तरे रक्षामन्त्री राजनाथसिंहः तत्र लण्डननगरे ब्रिटेन् देशस्य रक्षामन्त्रिणा ग्राण्ड् शॉप्स् इत्यनेन समं द्विपक्षीयम् उपवेशनम् आचरितवान्। अत्रान्तरे नेतृद्वयेन रक्षा-सुरक्षा-सहयोगविषयगतानि अनेकानि प्रकरणानि चर्चितानि। ब्रिटेन् विदेशमन्त्री सबलम् उक्तवान् यत् द्वयोः देशयोः मध्ये न केवलम् आदानप्रदानपराः सम्बन्धाः सन्ति, प्रत्युत देशद्वयम् अनेकाभिः समानताभिः अथ समन्वितलक्ष्यैः सममेव प्राकृतिकसहभागिताम् अपि सन्दत्ते। ध्येयं यत् द्विपक्षीयरक्षामन्त्रणायाः अनन्तरं भारत-ब्रिटेन् मध्ये सहमतिपत्राणि अपि हस्ताक्षरितं गतानि। इतः पूर्वं रक्षामन्त्री टेविस्टॉक स्क्वायर इत्यत्र राष्ट्रपितुः महात्मगान्धिनः प्रतिमायां पुष्पाञ्जलिम् अर्पितवान्। अथ लण्डननगरे कार्यक्रमस्य समारम्भं कृतवान्। रक्षामन्त्रिणे राजनाथसिंहाय हॉर्स गार्ड परेड ग्राउंड इत्यत्र गार्ड ऑफ ऑनर इति सैन्यसम्माननमपि प्रदत्तं गतम्। अवधेयं यत् रक्षामन्त्रिणः राजनाथसिंहस्य एषा आधिकारिकलण्डनयात्रा जनवरी मासस्य 8 दिनाङ्के आरब्धा आसीत्। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः जनवरी मासस्य 22 दिनाङ्के आयोजयिष्यमाणस्य श्रीराममन्दिरस्य प्राणप्रतिष्ठासमारोहस्य सज्जताः समीक्षितुं गतदिने रामनगरीम् अयोध्यां गतः आसीत्। तत्र सम्प्राप्ते सति योगी आदित्यनाथः राममन्दिरगर्भगृहे अथ हनुमानगढ़ीति मन्दिरे पूजाम् अनुष्ठितवान्। ततः अनन्तरं सः श्रीरामजन्मभूमितीर्थक्षेत्रस्य महासचिवेन चम्पतरायेण समम् अयोध्यानगरे राममन्दिरस्य प्राणप्रतिष्ठासमारोहाय विधीयमानाः सज्जताः अपि समीक्षितवान्। दिल्लीं राष्ट्रियराजधानीक्षेत्रं समेत्य समग्रे उत्तरभारते शैत्यप्रकोपः प्रवर्तमानः अस्ति। ऋतुविज्ञानविभागानुसारेण अधुना यावत् शीतवायोः प्रकोपः अस्ति। विविधराज्येषु निहारकारणेन सामान्यं जनजीवनं तत्र प्रभावितमस्ति। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः राजधान्यां नवदिल्ल्यां 23-अधिक-2000तमवर्षीयं राष्ट्रियकलामहोत्सवम् उद्घाटितवान्। एतस्मिन् अवसरे शिक्षाराज्यमन्त्री अन्नपूर्णादेवी अथ च शिक्षामन्त्रालयस्य सचिवः सञ्जयकुमारः उपस्थितः आसीत्। 4 दिवसीयस्य अस्य कलामहोत्सवस्य उद्घाटनसमारोहे देशस्य विभिन्नभागेभ्यः आगताः विद्यालयीयछात्राः स्वकलायाः प्रदर्शनं कृतवन्तः। राष्ट्रियकलामहोत्सवः एषः राष्ट्रियमाध्यमिकशिक्षायाः अन्तर्गतं शिक्षामन्त्रालयेन आयोज्यते। एतस्य उत्सवस्य उद्देश्यं देशस्य माध्यमिकविद्यालयस्तरेषु छात्रेषु कलात्मकप्रतिभायाः पोषणप्रदर्शनपुरस्सरं शिक्षाक्षेत्रे कलायाः संवर्धनमस्ति। एतस्मिन् अवसरे शिक्षामन्त्री धर्मेन्द्र प्रधानः उक्तवान् यत् राष्ट्रियशिक्षानीतेः अन्तर्गतं छात्रेभ्यः समावेशशिक्षा प्रदीयमाना अस्ति इति।
संयुक्तराज्ये अमेरिकायाः पूर्वराष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ 2020-वर्षे निर्वाचनपरिणामपरिवर्तनप्रकरणे फेडरल न्यायालये उपस्थितः अभवत्। वादश्रवणानन्तरं न्यायाधीशैः एतेषु कथनेषु गभीरः सन्देहः प्रकटितः। कथितम् एतस्मिन् प्रकरणे आरोपेषु वादप्रकरणे सुरक्षा भवेत् न वा इति न वक्तुं शक्नुमः। न्यायाधीशत्रयस्य पीठम् इत्थमपि अकथयत् यत् प्रकरणस्य एतस्मिन् पक्षे विचारणम् अस्मत् अधिकारक्षेत्रे कदाचिन्न भवेत्। एतेन हि सम्भावना अभिवृद्धा यत् प्रकरणे ट्रम्प इत्येषः समस्याः सम्मुखीकुर्यात्, यतः असौ विना प्रमाणम् आक्षिपन् वादं पञ्जीकारितवान्। तस्य कथनमस्ति सर्वेक्षणेषु असौ राष्ट्रपति बाइडेन् इत्येतस्मात् अग्रक्रमे आसीत्। ट्रम्प इत्यसौ पान्थाह्वानमपि कृतवान्, यदि आरोपाः प्रमाणिताः भविष्यन्ति तर्हि एतस्य परिणामाः समीचीनाः न भवेयुः। देशे कोलाहलः तु भविष्यति, सहैव अन्यानि रहस्यानिपि उद्घटितानि भवेयुः इति। मलेशिया ओपन बैडमिंटन प्रतियोगितायां लक्ष्यसेनः, एच.एस. प्रणयः अथ चिराग शेट्टी, सात्विक साईराज, रंकीरेड्डी इत्येतेषां युगलानि समाह्वानप्रदर्शनं करिष्यन्ति। श्रीकान्त तनीषा अश्विनी इत्यनयोः युगलं प्राप्तवत् द्वितीयचक्रम्। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।